गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ एकादशोऽध्यायः। ब्राह्मण उवाच अकोविदः कोविदवादवादान् वदस्यतो नातिविधां वरिष्ठः न सूरयो हि व्यवहारं येनं तत्त्वावमर्षेण सहामनन्ति तथैव राजन् उरुगार्हमेध वितान विद्योर्विजृम्भितेषु न वेदवादेषु हि तत्त्ववादः प्रायेण शुद्धो न चकास्ति साधुः न तस्य तत्त्वग्रहणाय साक्षाद् वरीयसीरपि वाचः समासन् स्वप्ने निरुक्त्या गृहं येदि सौख्यं न यस्य हेयानुमितं स्वयं स्यात् यावन्मनो रजसा पुरुषस्य सत्त्वेन वा तमसा वानुरुद्धं चेतोभिराकूतिभिरातनोति निरङ्कुशं कुशलं चेतरं वा स वासनात्मा विषयोपरक्तो गुणप्रवाहो विकृतः षोडशात्मा बिभ्रत्पृथङ्नामभिरूपभेदम् अन्तर्बहिष्वं च पुरैस्तनोति दुःखं सुखं व्यतिरिक्तं च तीव्रं कालोपपन्नं फलमाव्यनक्ति आलिङ्ग्यमाया रचितान्तरात्मा स्वदेहिनं संसृतिचक्रकूटः तावानयं व्यवहारः सदा विहि क्षेत्रज्ञसाक्ष्यो भवति स्थूलसूक्ष्मः तस्मान्मनोलिङ्गमधो वदन्ति गुणागुणत्वस्य परावरस्य गुणानुरक्तं व्यसनाय जन्तोः क्षेमाय नैर्गुण्यमतो मनस्यात् यथा प्रदीपो घृतवर्तिमश्नन् शिखास धूमा भजति ह्यन्यथा स्वं पदं तथा गुणकर्मानुबद्धं वृत्तिर्मनश्रयतेऽन्यत्र तत्त्वम् एकादशासन्मनसो हि वृत्तयः आकूतयः पञ्चदियोऽभिमानः मात्राणि कर्माणि पुरं च तासां वदन्ति हैकादशवीरभूमिः गन्धाकृतिस्पर्शरसश्रवांसि विसर्गरत्यर्त्यभिजल्पशिल्पाः एकादशं स्वीकरणं ममेति शय्यामहं द्वादशम् एकाहुः द्रव्यस्वभावाशयकर्मकालैः एकादशामी मनसो विकाराः सहस्रशः शतशः कोटिशश्च क्षेत्रज्ञतो न मितो न स्वतः स्युः क्षेत्रज्ञयेता मनसो विभूतिः जीवस्य माया रचितस्य नित्याः आविर्हिताः क्वापि तिरोहिताश्च शुद्धो विचिष्टे ह्यविशुद्धकर्तुः क्षेत्रज्ञात्मा पुरुषः पुराणः साक्षात् स्वयं ज्योतिरजः परेशः नारायणो भगवान् वासुदेवः स्वमाययात्मन्यवधीयमानः यतानिलस्तावरजङ्गमानाम् आत्मस्वरूपेण निविष्टयीषेत् एवं परो भगवान् वासुदेवः क्षेत्रज्ञात्मी धामनुप्रविष्टः न यावदेतां तनुभृन्नरेन्द्र विदूय मायां वयुनोदयेन विमुक्तसङ्गो जितषट्सपत्नो वेदात्मतत्त्वं भ्रमतीह तावत्
न यावधेतन्मनात्मलिङ्गं संसारतापावपनं जनस्य यच्चोकमोहामयरागलोभ वैरानुबन्धं ममतां विधत्ते भ्रातृव्यं येनं तदब्रवीर्यम् उपेक्षयाध्येदितमप्रमत्तः गुरोर्हरेश्चरणोपसनास्त्रो जहीव्यलीकं स्वयमात्ममोषम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ब्राह्मणरघुगणसंवादे एकादशोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।